हरि ओम श्री गुरुभ्यो नमः श्री कृष्णाय नमः। विल स्टार्ट विद द ध्यान श्लोक। सो टुडे वी विल बी डूइंग चैप्टर 3 श्लोकस 11 टू 20। ओके सो या नेक्स्ट स्लाइड प्लीज। नारायणं सुरगुरुं जगदेकनाथं भक्तप्रियं सकललोकनमस्कृतं च त्रैगुण्यवर्जितमजं विभुमाद्यमीशं वन्दे भवघ्नम् अमरासुरसिद्धवन्द्यम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। ओके सो श्लोका 11 स्टार्ट। देवान् भावयतानेन देवान् भावयतानेन ते देवा भावयन्तु वः। ते देवा भावयन्तु वः परस्परं भावयन्तः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। श्रेयः परमवाप्स्यथ देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् भोगान् हि वो देवाः। इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः। दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः। तैर्दत्त दानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः। यो भुङ्क्तेस्तेन एव सः इष्टान् भोगान् हि वो देवाः। दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः। यो भुङ्क्तेस्तेन एव सः। इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तः। यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः। मुच्यन्ते
चन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापा। भुञ्जते ते त्वघं पापाः ये पचन्त्यात्मकारणात्। ये पचन्त्यात्मकारणात् प्रीवियस स्लाइड प्लीज। ओ सॉरी यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापाः ये पचन्त्यात्मकारणात्। यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापाः ये पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि। अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः। पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यः। यज्ञाद्भवति पर्जन्यः यज्ञः कर्म समुद्भवः। यज्ञः कर्म समुद्भवः अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यः यज्ञः कर्म समुद्भवः। अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। नित्यं यज्ञे प्रतिष्ठितम् कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रम्। एवं प्रवर्तितं चक्रम् नानुवर्तयतीह यः। नानुवर्तयतीह यः अघायुरिन्द्रिया रामः। अघायुरीन्द्रिया रामः मोघं पार्थ सजीवति। मोघं पार्थ स जीवति
एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः अघायुरिन्द्रियारामः मोघं पार्थ स जीवति। एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः मोघं पार्थ स जीवति। यस्मात् मरतिरेव स्यात्। यस्मात् मरतिरेव स्यात् आत्मतृप्तश्च मानवः। आत्मतृप्तश्च मानवः। आत्मन्येव च सन्तुष्टः। आत्मन्नेव च सन्तुष्टः। तस्य कार्यं न विद्यते। तस्य कार्यं न विद्यते। यस्त्वात् मरतिरेव स्यात् आत्मतृप्तश्च मानवः। आत्मन्येव च सन्तुष्टः। तस्य कार्यं न विद्यते। यस्मात् यस्मात् मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्नेव च सन्तुष्टः तस्य कार्यं न विद्यते। We'll just repeat this one. I'll also repeat this one, the same shloka again, 17. Yastvat marativeva syat atmatruptascha manavaha atmanyeva cha santushtah tasya karyam na vidyate. यस्त्वात् मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्नेव च सन्तुष्टः तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थः। नैव तस्य कृतेनार्थः। नाकृतेनेह कश्चन। नाकृतेनेह कश्चन। न चास्य सर्वभूतेषु। न चास्य सर्वभूतेषु। कश्चिदर्थव्यपाश्रयः। कश्चिदर्थव्यपाश्रयः। नैव तस्य कृतेनार्थः। नाकृतेनेह कश्चन। न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। नैव तस्य कृतेनार्थः नाकृतेनेह कश्चन। न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्तः सततम्। तस्मादसक्तः सततम्। कार्यं कर्म समाचर। कार्यं कर्म समाचर। असक्तो ह्याचरन् कर्म। असक्तो ह्याचरन् कर्म। परमाप्नोति पूरुषः।
परमाप्नोति पुरुषः। तस्मादसक्तः सततं कार्यं कर्म समाचर, असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। तस्मादसक्तः सततं कार्यं कर्म समाचर, असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव हि संसिद्धिम्। कर्मणैव हि संसिद्धिम्। आस्थिता जनकादयः। आस्थिता जनकादयः। लोकसङ्ग्रहमेवापि। लोकसङ्ग्रहमेवापि। सम्पश्यन् कर्तुमर्हसि। सम्पश्यन् कर्तुमर्हसि। कर्मणैव हि संसिद्धिम्। आस्थिता जनकादयः। लोकसङ्ग्रहमेवापि। सम्पश्यन् कर्तुमर्हसि। कर्मणैव हि संसिद्धिम्। आस्थिता जनकादयः। लोकसङ्ग्रहमेवापि। सम्पश्यन् कर्तुमर्हसि। Thank you, Veena ji. Any doubts in any of these 10 shlokas? Okay. If not, we will go ahead with the last week's 10 shlokas, number 1 to 10. And Veena ji has, sorry, Kusum ji has agreed to recite. So, Kusum ji, over to you. थैंक यू। हरि ओम। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच, जायसी चेत् कर्मणस्थे मता बुद्धिर्जनार्दना, तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे। तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच, लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां। न कर्मणाम् अनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते, न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत्। कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य य अस्ते मनसा स्मरन्, य आस्ते मनसा स्मरन्, इन्द्रियार्थान् विमूढात्मा मिथ्याचारः सः उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन, कर्मेन्द्रियैः कर्मयोगम् आसक्तः स विशिष्यते। नियतं कुरु कर्मत्वं कर्म ज्यायो ह्यकर्मणः।
शरीरयात्रापि च ते न प्रसिद्ध्येदकर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तः सङ्घः समाचर। स यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः, अनेन प्रसविष्यध्वं एष वोऽस्त्विष्टकामदुख्। हरि ओम्। Thank you, Kusum ji. Excellent chanting. Thank you. Really, Thank you. really, very well done. So, coming back to today's shlokas again, 11 to 20. So, who wants to go for the first one? I'll start off. Yes, thanks, Sajid. Devan bhavayata nena tadeva bhavayantu vah. परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। Yeah, that's right. When the last one you said was right. इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः, तैर्दत्तान् प्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः। यज्ञशिष्टाशिनः मुच्यन्ते किल्बिषैः, भुञ्जते ते त्वकं पापाः, ये पचन्त्यात्मकारणात्। Correct, the words are right. I'll do the next one. Annad bhavanti bhutani parjanyad anna sambhavah, yajnad bhavati parjanyah, yajna karma samudbhavah. Do the 15th one. Yeah, go ahead, Raj. Karma brahmodbhavam vidhi brahmakshara samudbhavah भवम् तस्मा सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कैन आई डू वन मोर? यस, ऑफ कोर्स। एवं प्रवर्तितं चक्रं नानु वर्तयति यः, अघायुरीन्द्रिया रामः मोघं पार्थ स जीवति। नेक्स्ट। दिस इज अ न्यू सेशन, सो यस यू कैन गो अहेड। स्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः, आत्मन्येव च सन्तुष्टः, तस्य कार्यं न विद्यते। करेक्ट्। नेक्स्ट वन्। नैव तस्य कृते नार्थः न कृते नेह कश्चन, न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। Thank you. Shall I read? Yes, Sheila ji, please go ahead. It is 19, yeah. Tasmāda satatam kāryam karma samācara, asakto hyācaran karma
परमाप्नोति पुरुषः पूर्य थैंक यू दैट्स करेक्ट थैंक यू ओके लास्ट वन यस रामजी कर्मणैव हि संसिद्धिमम् अस्थिता जनकादयः लोकसंग्रहमेवापि संपश्यन् कर्तुमर्हसि Hastita, but yeah, Mr. Peters, correct. Okay, wonderful. Yeah, everyone has been chanting so beautifully. Excellent. Just a few minutes. Any questions on anyone wants to? Anyone wants any questions on any of these shlokas or any wants to repeat? Okay, so if no further questions, yeah. Then we will close the session. Shri Krishna Arpanamastu, and we'll join again for the 3 o'clock lecture. Thank you. Thank you.